अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् प्रमुखाः वार्ताः आदौ। प्रधानमन्त्री नरेन्द्र मोदी अद्य मन की बात इत्येतेन स्वमासिक कार्यक्रमेण स्वविचारान् समुपस्थापयिष्यति। मासिकस्य कार्यक्रमस्य एतस्य अद्य 18अधिकैकशततमः भागः प्रसारितः स्यात्। गृहमन्त्री अमित शाहः अद्य विजयवाड़ा क्षेत्रे एनडीआरएफ इत्येतस्य 20तमे स्थापनादिवसकार्यक्रमे भागं गृह्णीयात्। राष्ट्रीय आपदा प्रबन्धन संस्थानस्य दक्षिणी परिसरस्य उद्घाटनं कुर्यात् अद्य असौ। अभिनेतारं सैफ अली खान इत्येतमालक्ष्य जाते आक्रमणे आक्रान्ता ठाणे क्षेत्रे निगडितः। आरक्षानुसारेण निगडितः आरोपी विजयदासः स्वीकृतवान् स्वीयम् अपराधम्। अन्ताराष्ट्रियवार्तासु गाजा संघर्षविरामारम्भात् पूर्वमेव नेतन्याहू इत्येतस्य तर्जना। इस्रायेलदेशस्य पार्श्वे संघर्षविरामावधेः पश्चादपि गाजा क्षेत्रे खो-खो विश्वचषक प्रतियोगितायां भारतीय पुरुष महिला दलद्वयमेव प्राप्त प्रवेशम्। अन्त्यचक्रे वर्गद्वये एव संघर्षः नेपाल दलविरुद्धमेव। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11:00 देश-विदेशस्थजनैः सह स्वविचारान् समुपस्थापयिष्यति। मासिकः मुख्यतः आकाशवाणी परस्य कार्यक्रमस्य मन की बात इत्येतस्य अद्य 18अधिकैकतमः भागः प्रसारितः भवेत्। कार्यक्रमः एषः आकाशवाणी दूरदर्शनयोः समस्तकेन्द्रेभ्यः अन्तर्जालफलकेभ्यः दूरभाषानुप्रयोगात् च प्रसारितः भवेत्। हिन्द्यां प्रसारणात् परम् एतस्य कार्यक्रमस्य क्षेत्रीयभाषासु अपि प्रसारणं यथासमयं जायेत। प्रायशः कार्यक्रमः एषः प्रतिमासम् अन्तिमे रविवासरे एव प्रसार्यते। परम् एतस्मिन् क्रमे ततः पूर्वमेव एतस्य प्रसारणं जायेत इति अवधेयास्पदम्। लोकसभाध्यक्षः ओम बिरला इत्यसौ कोटानगरे विद्यार्थिभ्यः अपूर्वं पदक्षेपं प्रवर्तितवान्। असौ गुरुवासरे तावत् श्रीनाथपुरम् इत्यस्य लॉरेन्स मेयो इत्याख्यात् विद्यालयात् स्टूडेंट कनेक्ट प्रोग्राम इति छात्र संयोजित कार्यक्रमान्तर्गतं दूरभाषपारपत्रसेवायानं समारब्धवान्। एवमेतेन विद्यार्थिभ्यः विद्यालयेषु किं वा महाविद्यालयेषु एव पारपत्रनिर्माणसौविध्यं लब्धं स्यात्। एतस्मिन् अवसरे लोकसभाध्यक्षः अवदत् यत् सौविध्येन हि एतेन छात्राः स्वपारपत्रनिर्माणाय विद्यालयेषु महाविद्यालयेषु वा आवेदनं कर्तुं शक्नुयुः। मोबाइल पासपोर्ट सेवाओं के माध्यम से सभी विद्यालयों के अंदर, महाविद्यालयों के अंदर, विश्वविद्यालय के अंदर ये पासपोर्ट बनाने की एक ऐसी सेवाएं हैं जो घर के दरवाजे के बाहर आपको पासपोर्ट की सेवाएं मिल रही हैं। भारत के प्रधानमंत्री माननीय नरेंद्र मोदी जी के नेतृत्व में पासपोर्ट सेवाओं को त्वरित और जल्दी बनाने का महत्वपूर्ण निर्णय। अभी तक 1 लाख पासपोर्ट कोटा क्षेत्रीय पासपोर्ट में बन चुके हैं। मैं इसके लिए यहाँ के सभी अधिकारियों को धन्यवाद देता हूँ। इस्रायेलदेशस्य मन्त्रिमण्डलेन गाजा संघर्षविरामसन्धिः अन्ततः सर्वथा स्वीकृतः। 33 संख्याकाः बन्धकाः तावत् एतदनु एव प्रथमचरणे विमोचिताः भवेयुः। संघर्षविरामावधिकः सन्धिः वस्तुतः अद्य प्रभृते एव अनुपाल्यमानः अस्ति। इस्रायेलदेशस्य प्रधानमन्त्रिणः नेतन्याहू इत्येतस्य कार्यालयेन एकस्मिन् संक्षिप्तवक्तव्ये एतद् अभिप्रमाणितं यत् 6 होरावधिं यावत् प्रचलिते उपवेशने सन्धिनिर्णयः एषः अन्ततः अभ्युपगतः इति। तावत् नेतन्याहू इत्येतेन एषा तर्जना अपि ख्यापिता यत् गाजा संघर्षविरामावधिं वयं न्यक्कर्तुमपि शक्नुमः इति।
दक्षिण कोरिया देशे महाभियोगं सम्मुखीकुर्वन् तत्रत्यः राष्ट्रपतिः यून् सुक् योल् इत्येषः आरक्षनिगडने अस्ति। परं तेन आरक्षनिगडनं स्वीयं दृश्याङ्कनमाध्यमेन सर्वथा अवैधं ख्यापितम्। असौ तावत् सहस्राधिकारक्षाधिकारिभिः राष्ट्रपत्यावासे प्रविश्य निगडितः आसीत्। यून् सुक् योल् इत्यसौ वस्तुतः गतवर्षस्य डिसेम्बर् मासिकस्य 3 दिनाङ्के तत्र दक्षिणकोरियादेशे समग्रसैन्यशासनम् उद्घोषितमासीत्। परं स्वीयोद्घोषणायाः विरोधे जाते तेन स्वनिर्णयः प्रत्यावर्तितः अपि। ततः डिसेम्बर् मासस्य 14 दिनाङ्के यून् सुक् योल् इत्येतं विरुध्य महाभियोगप्रस्तावः तत्र संसदि अभ्युपगतः। परं राष्ट्रपतिपदात् असौ देशस्य संवैधानिकेन न्यायालयेनैव अपाकर्तुं शक्यते इति अवधेयास्पदं तथ्यम्। एतामेव वार्तां वयं पुनः प्रसारयामः। दक्षिणकोरियादेशे महाभियोगं सम्मुखीकुर्वन् तत्रत्यः राष्ट्रपतिः यून् सुक् योल् इत्येषः आरक्षनिगडने अस्ति। परं तेन आरक्षनिगडनं स्वीयं दृश्याङ्कनमाध्यमेन सर्वथा न्यकृतः। असौ तावत् सहस्राधिकरक्षाधिकारिभिः राष्ट्रपत्यावासे प्रविश्य निगडितः आसीत्। यून् सुक् योल् इत्येषौ वस्तुतः गतवर्षस्य डिसेम्बर् मासस्य 3 दिनाङ्के तत्र दक्षिणकोरियादेशे समग्रसैन्यशासनम् उद्घुष्टवान् आसीत्। परं स्वीयोद्घोषणायाः विरोधे जाते तेन स्वनिर्णयः प्रत्यावर्तितः। ततः डिसेम्बर् मासस्य 14 दिनाङ्के यून् सुक् योल् इत्येतं विरुध्य महाभियोगप्रस्तावः तत्र संसदि अभ्युपगतः। परं राष्ट्रपतिपदात् असौ देशस्य संवैधानिकेन न्यायालयेनैव अपाकर्तुं शक्यते इति अवधेयास्पदं तथ्यम्। अथ महाकुम्भसम्बद्धा वार्ता। तावत् तीर्थराजे प्रयागराजे अस्मदीया सहयोगिनी लता वसिष्ठः तत्र उपस्थिता अस्ति। तत्र अहं ज्ञातुकामः तत्र किम् अस्ति तत्र वातावरणं किं च अत्र भवति प्रस्तौति विशेषम्। धन्यवादः नारायण दत्त। सुप्रभातं दर्शकाः। ज्ञान ध्यान परिपूरितस्य पुण्य प्रयागराजतः संगमधरातः भवतां समेषामपि स्वागतम्। तीर्थराजे पावन प्रयागे समारब्धस्य सनातन संस्कृतेः अद्भुतस्य अलौकिकस्य श्रद्धा समन्वितस्य महाकुम्भ महोत्सवस्य अद्य 7मः दिवसः अस्ति। प्रतिदिनं सोत्साहम् अत्र प्रभूत संख्यायां समागत्य श्रद्धालवः पुण्यावगाहनं कुर्वन्तः सन्ति। अथ संगमतटे आयोज्यमानेषु अनेकेषु आध्यात्मिक गतिविधिषु अपि सोत्साहं सहभागितां समाचरन्तः सन्ति। आयान्तु त्रिवेणी इत्याख्ये संगमे साधु सन्तैः आयोज्यमानानां कतिपय गतिविधीनां विषये जानीमः। तावत् ऋषिमुनि तपस्विनां ज्ञानतीर्थस्थले प्रयागराजे 44,000 अनन्तरं सनातन संस्कृतेः बृहत्तमः अलौकिकः दिव्यः भव्यः च महाकुम्भ महोत्सवः आयोज्यमानः अस्ति। यत्र प्रभूत संख्यायां श्रद्धालु सागरः समागत्य तीर्थस्थले न केवलं पुण्यावगाहनमेव करोति, प्रत्युत संगमतटे कल्पवासे संलग्नानां साधु संतानां सान्निध्यम् अध्यात्म ज्ञानं च अवाप्य संतृप्तम् अनुभवति। तावत् एतस्मिन्नेव क्रमे तीर्थराजे प्रयागे प्रायः सार्धैकमासात्मकः विश्वस्य बृहत्तमः अलौकिकः च आध्यात्मिक सांस्कृतिक महाकुम्भ महोत्सवः सश्रद्धं समाचर्यमाणः अस्ति। महाकुम्भावसरे अन्यैः आध्यात्मिक कर्मानुष्ठानैः सममेव यज्ञानुष्ठानादीनामपि भवति विशिष्टं महत्त्वम्। अतः संगमधरायाम् अनेके आश्रमाः साधु सन्ताः ब्रह्मचारिणः च सन्ति, ये हि खलु महाकुम्भ पर्वणः समारम्भेण सममेव प्रतिदिनात्मकं यज्ञानुष्ठानं विधीयमानाः सन्ति। अत्रान्तरे साक्षात् संगमतटे स्थापितेन परमार्थनिकेतनाश्रमद्वारा अपि यज्ञानुष्ठानं विधीयमानमस्ति। स्वाहा तत्सवितुर्वरेण्यं
भार्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। मकर राशि गतो सूर्ये वृष राशि बृहस्पतो प्रयागे भवेत् कुंभ सर्वसौख्य विवर्धनः। प्रयाग तटे त्रिवेणी तटे अस्मिन् परमार्थ निकेतन आश्रम मध्ये दिव्य विश्व शांति सुदर्शन महायज्ञ शुभारंभ भवति। प्रतिदिने मम सहयोगी आचार्यगण द्वारा निरंतर यज्ञाहुति यज्ञ वैदिक मंत्रोच्चार पूर्वक कुर्वन्ति। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। एतेन सममेव संगमतटे आश्रमे अध्ययनरताः ब्रह्मचारिणः सुमधुरस्वरेण शुद्धमन्त्रोच्चार पुरस्सरं प्रतिदिनं विश्वकल्याणाय शान्तिप्रदां गङ्गारतीमपि कुर्वन्ति, येन तीर्थस्थले महाकुम्भमहोत्सवे देशविदेशेभ्यः सश्रद्धं समागताः श्रद्धालवः संगमवातावरणम् इतोपि भक्तिमयम् अनुभवन्ति। बहुशोभनं लते। तर्हि भवद्भिः साक्षात् एव जी अस्तु बहुशोभनं। तत्र भवत्या विज्ञापितं यत् कथमिव महाकुम्भावसरे तत्र संस्कृतेः निदर्शनं यथायथं जायमानमस्ति इति। तावत् पुनरपि वयम् आगमिष्यामः तत्र भवतीं तत्र ज्ञास्यामः यत् तत्र भवत्याः पार्श्वे आगमिष्यामः यत् कथमिव तत्र महाकुम्भस्य अवसरे संस्कृतस्य अथ संस्कृतेः अपि तत्र यथायथं तत्र प्रदर्शनं जायते इति। तावत् प्रियवीक्षकाः वार्तावल्याः च समीक्षकाः अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कस्य पुनः प्रसारणम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् प्रातः 7:30 जायेत प्रसारणम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।